अथ द्वितीयोऽध्यायः। श्रीशुक उवाच इति भागवतः पृष्टः क्षत्रावार्तां प्रियाश्रयाम् प्रतिवक्तुं न चोत्सेह औत्कण्ठ्यात् स्मारितेश्वरः। यः पञ्चहायनो मात्रा प्रातराशाय याचितः तन्नैच्छद्रचयन् यस्य सपर्यां बाललीलया स कथं सेवया तस्य कालेन जरसं गतः पृष्टो वार्तां प्रतिब्रूयात् भर्तुः पादावनुस्मरन्। समुहूर्तम् अभूत् तूष्णीं कृष्णाङ्घ्रिसुधया वृषम् तीव्रेण भक्तियोगेन निमग्नः साधु निर्वृतः पुलकोद्भिन्न सर्वाङ्गो मुञ्चन्मीलदृशा शुचः पूर्णार्तो लक्षितस्तेन स्नेहप्रसरसम्प्लुतः शनकैः भगवल्लोकात् नृलोकं पुनरागतः विमृज्य नेत्रे विदुरम् प्रत्याहोद्धव उत्स्मयन्। उद्धव उवाच कृष्णद्युमणिनिं लोचे गीर्णेष्वजगरेणः किं नु नः कुशलं ब्रूयाम् गतश्रीषु गृहेष्वहम् दुर्भगो बत लोकोऽयम् यदवो नितरामपि ये संवसन्तो न विदुः हरिं वीणा इवोडुपम् इङ्गितज्ञाः पुरुप्रौढा एकारामाश्च सात्वताः सात्वतां ऋषभं सर्वे भूतावासं ममं जत देवस्य मायया स्पृष्टा ये चान्यद् असदाश्रिताः भ्राम्यते दीर्न तद्वाक्यैः आत्मन्युक्तात्मनो हरौ प्रदर्श्यातप्ततपसाम् अवितृप्तदृशां नृणाम् आदायान्तरधाद्यस्तु स्वबिम्बं लोकलोचनम् यन्मर्त्यलीलौपैकं स्वयोग मायाबलं दर्शयता गृहीतम् विस्मापनं स्वस्य च सौभगर्देः परं पदं भूषणभूषणाङ्गम् यद्धर्मसूनोर्बत राजसूये निरीक्ष्य दृक्स्वस्त्ययनं त्रिलोकः कार्त्स्नेन चाद्येह गतं विदातुः अर्वाक्सृतौ कौशलमित्यमन्यत यस्यानुरागप्लुतः सरास लीलावलोकप्रतिलब्धमानाः व्रजस्त्रियो दृग्भिरनुप्रवृत्त धियोवतस्तुः किल कृत्यशेषाः स्वशान्तरूपेष्वितरैः स्वरूपैः अभ्यर्ध्यमानेष्वनुकम्पितात्मा परावरेशो महदंशयुक्तो ह्यजोऽपि जातो भगवान् यथाग्निः मां खेदयत्येतदजस्य जन्म विडम्बनं यद्वसुदेवगेहे व्रजे च वासो हरिभयादिव स्वयं पुराद्व्यवात्सीत् यदनन्तवीर्यः दुनोति चेतः स्मरतो ममैतत् यदाह पादौ अभिवन्द्य पित्रोः ताताम्बकंसात् पुरुषङ्कितानां प्रसीदतं नो कृतनिष्कृतीनां को वा अमुष्याङ्घ्रिसरोजरेणुम् विस्मर्तुमीशीतपुमान् विजिघ्रन् यो विस्फुरत् भ्रूविटपेन भूमेः भारं कृतान्तेन तिरश्चकार दृष्टा भवद्भिः ननु राजसूये चैद्यस्य कृष्णं द्विषतोऽपि सिद्धिः यां योगिनः संस्पृहयन्ति सम्यक् योगेन कस्तद्विरहं सहेत तथैव चान्ये नरलोकवीरा याहवे कृष्णमुखारविन्दम् नेत्रैः पिबन्तो नयनाभिरामम्
पार्थास्त्रपूताः पदमापुरस्य स्वयं त्वसाम्यातिशयस्त्रधीशः स्वाराज्यलक्ष्म्याप्तसमस्तकामः बलिं हरद्भिः चिरलोकपालैः किरीटकोट्येडितपादपीठः तत्तस्य कैङ्कर्यम् अलम्भृतान्नो विग्लापयत्यङ्गयदुग्रसेनम् तिष्ठन्निषण्णम् परमेष्टिधिष्ण्ये न्यबोधयत् देवनिधारयेति अहो बकीयम् स्तनकालकूटम् जिगांसयापायेदप्यसाध्वी लेभे गतिम् दातृचिताम् तदोऽन्यम् कं वा दयाळुम् शरणम् व्रजेम अहो बकीयम् स्तनकालकूटम् जिगांसयापायेदप्यसाध्वी लेभे गतिम् दातृचिताम् ततोऽन्यम् कं वा दयाळुम् शरणम् व्रजेम मन्ये सुरान् भागवतां स्त्रधीशे संरम्भमार्गाविनिविष्टचित्तान् ये संयुगे चक्षततार्क्ष्यपुत्रम् अंसे सुनाभायुधम् आपतन्तम् वसुदेवस्य देवक्याम् जातो भोजेन्द्रबन्धने चिकीर्षुः भगवानस्याः शमजेनाभियाचितः ततो नन्दव्रजमितः पित्रा कंसाद्विभिव्यत 11 समास्तत्र गूढार्चिः सबलो वसत् परीतो वत्सपैर्वत्सान् चारयन् व्यहरद्विभुः यमुनोपवने कूजत् द्विजसङ्कुलिताङ्घ्रिपे कौमारीं दर्शयंश्चेष्टाम् प्रेक्षणीयाम् व्रजौकसाम् रुदन्निव हसन्मुग्ध बालसिंहावलोकनः स एव गोधनम् लक्ष्म्या निकेतम् सितगोवृषम् चारयन् अनुगान् गोपान् रणद्वेणुररीरमत् प्रयुक्तान् भोजराजेन मायिनः कामरूपिणः लीलया व्यनुदत्तांस्तान् बालः क्रीडनगानिव विपन्नान् विषपानेन निगृह्य भुजगाधिपम् उत्थाप्यापाययद्गावः तत्तोऽयम् प्रकृतिस्थितम् अयाजयद्गोसवेन गोपराजम् द्विजोत्तमैः वित्तस्य जोरुभारस्य चिकीर्षन् सद्व्ययम् विभुः वर्षतीन्द्रे व्रजः कोपाद् भग्नमानेति विह्वलः गोत्रनीलातपत्रेण त्रादो भद्रानुगृह्णता शरच्छशिखरैर्मृष्टम् मानयन् रजनीमुखम् गायन् कलपदम् रेमे स्त्रीणाम् मण्डलमण्डनः इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् तृतीयस्कन्धे 2. श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणम् गोविन्द गोविन्द सद्गुरुनाथ महाराज की जय।